वामहे कविं कवीनामुपमश्रवस्ताम् येष्टारं ब्रह्मणां ब्रह्मणस्पदाः न शृण्वन्नोतिभिस्सेदसादनम् त्वया देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतु आयुष्टे विश्वतो दतदयमग्रवरेण्यः नमस्ते प्राण आयति वरायक्ष्मको सुवामिते आयुर्दायने विशोषाणो घृतप्रदीपो घृतयो निरेधि घृतं वीर्वा मधुरार्कव्यं विदेव पुत्रमभिरक्षतादिमाम् आसत्येन रसावृतमानो निवेशयन्नमृतं मरतिं च हिरण्येन सवितारथेना देवो यादिभुवना विपश्यन् गिरामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमानः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 अमङ्गस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंसि समनप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदकुंसञ्जविचैति सर्वं यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं तदुभव्यमा इदं तदक्षरे परमे व्योमन्वा येनावृतं च दिवं महीं च येनादित्यस्तपतिरेण साभ्राजसा च यमन्तः समुद्रे कवयो वयन्ति तक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूदितो येन जीवान् व्यशसंजभूम्याम् यतोषधीभिः पुरुषान् पशो विशविवेश भूतानि चराचराणि अतः परन्नान्यदनीयसंविवरान् परयन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेव तदन्तरु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् इष्टापूर्तं बहुधा जातं जायमानं विश्वं विभक्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदुचन्द्रमाः तदेव शुक्रमनुदं तद्ब्रह्मरतापः स प्रजापतिः सर्वे निमेषा जज्ञिरे विद्युतः पुरुषादधि कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः अर्धमासा मासा ऋतवः संवत्सरश्च कल्पन्ताम् सापः प्रदुषे इमे अन्तरिक्षमतो सुवः नैनमूर्ध्वन्न तिर्यञ्जन्न मध्ये परिजग्रभत न तस्येषे कश्चन तस्य नाम महत्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कष्टनैनम् हृदा मनीषा मनसाभिक्लुप्तो य एनं विदुरवृतास्ते भवन्ति अद्भ्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रतिशोधि सर्वाः पूर्वो यातः स भूगर्भे अन्तः स विजायमानस्य च दृश्यमानः प्रत्यङ्मुखास्तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पाद सम्बाहुभ्यान्नमति सम्पदत्रीर्या वा पृथिवी जनयन् देव एकः वेणस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीरम् यस्मिन्निदकुंसञ्चमितैककुंसमोतः प्रोतश्च विभुक्तुलासु पृथद्वोचे अमृतन्न विद्वान् गन्धर्वो नाम निहितं गुहासु त्रीणि पदानि हिता गुहासु यस्तद्वेद स पितुः पिता सत स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्त्रिये धामान्यभ्यैरयन्ता परित्या वा पृथिवीयन्ति सत्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुं विततं विसृज्य तदपश्यत्तदभवत्प्रजासु परीत्य लोकान् परीत्य भूतानि परीत्य सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमया ऋतस्यात्मनात्मानमभिसम्बभूव
सतसस्पतिमद्भुतम् प्रियमिन्द्रस्य काम्यम् सनिम् मेधामयाशिषम् उद्दीप्य स्वरातवेदोपघ्नन्निर्वृतिम् मम पशोभिश्च मह्यमावह जीवनम् च दिशो दिशाम् मानो हि जातवेदो कामश्वम् पुरुषम् जगत अभिप्रदग्नागैः श्रिया मा परिपादया पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् भास्कराय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रश्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्विर्यकाय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सहस्रपरमा देवी शतमूलाश्राङ्कुरा सर्वगं हरतु मे पापं दूर्वादुःस्वप्ननाशिनी काण्डात् प्रवहन्त्रीवरुणपरुणपरि देवानो दूर्वे प्रथमसहस्रेण शतेन वा या शतेन प्रथमोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्वमां पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना मृत्तिके हर मे पापय्यन्मया दुष्कृतं कृतं मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितं मृत्तिके प्रतिष्ठिते सर्वं तन्मे नरुणमृत्तिके तया हतेन पापेन गच्छामि परमाङ्गलिं यद इन्द्रभयामहे ततो न अभयं कृधि मघवन् शक्तिरवदन्न ऊदये विद्विषा विमृतो जहि स्वस्तिरा विषस्पतिर्वृत्वा विमृतो वशे वृषेन्द्रः पुरवेतु न स्वस्तिरा भयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो परिष्णनेमि स्वस्ति नो बृहस्पतिर्दधातु आपान्तमन्यस्य परप्रभर्माधुनिष्यमे वाञ्छलमागमृजेषे सोमो विश्वान्यतसावनानि नागवागेन्द्रं प्रतिमानानि देवो ब्रह्मज्ञानं प्रथमं पुरस्तात् श्रीमदस्वरुषो भेनावः सबुद्ध्या उपमास्य विष्ठाः सदश्च योनिमसदश्च विवः स्योना पृथिविवान् रक्षा निवेशने यच्छानशरमसप्तहाः गन्धद्वारान्दुरादर्शान् नित्यनुष्ठाङ्करीष्णीम् ईश्वरीं सर्वभूतानां काम्योमग्मयेष्यम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाश्चन्दो विधिमान् सोपाननपजय्यमभ्यजयन् महावेन्द्रो वज्रबाहुषोडशीशनमयच्छृणु स्वस्ति नो भगवा करोतु हन्तु पाप्मानयोऽस्मान् वेष्टि सोमानकस्मरणं गृह्णहि ब्रह्मणस्पदे कक्षीवन्तय्यौषिधम् शरीरं यज्ञशमलङ्कुशीलं तस्मिन् सेदतयोऽस्मान् वेष्टि चरणं पवित्रं विदतं पुराणं येन भूतस्सरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूतानि पाप्मानमरादिन्दरेम सजोषा इन्द्रसरणो मरुद्भिः सोमं विवरुत्रहञ्चोरपिपान् जहि शत्रुमुकुटममृतोऽस्मादाभयं गृणै विश्वतो नः सुमित्रा नः भवोष
सन्तुर्मित्रास्तस्मै भूयासुर्योऽस्मान्वेष्टियम् च वयम् विश्वः आपोहिष्ठामयो भवस्तानमूर्जे दधातुना महेरणाय चक्षुषे यो वश्यवतमोरसस्तस्य भाजयते हनः उषरीरिव मातरः तस्मादरङ्गमामभो यस्यक्षया यजुनः आपो जनैराजनः हिरण्यशृङ्गम् वरुणम् प्रपद्ये तीर्थम् मे देहि याजुलः यन्मया भुक्तमसाधूनाम् भावेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतम् कृतम् तन्न इन्द्रो वरुणो बृहस्पतिस्तविराज वदन्तु पुनः पुनः नमो सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदवाङ्गोरयमेध्ययदशान्तम् तदपगच्छाद हत्याशनाददीपानाद्यच्चौग्रा प्रतिग्रहाद तन्नो वरुणो राजा पाणिनाय वमसतु सोऽहमपापो निरजोदिनमोक्तो वक्रयद्विषः नारस्यष्टमानय्य गच्छेत् ब्रह्मणोपदाम् यश्चाप्सु वरुणस्य पुनात्मकमर्षणः इमम् मे गङ्गे यमुने सरस्वति शुक्लस्तोमकोसजदा वर्ष्ण्या असिक्रियामरुद्रेयस्यार्जिकीये शृणुयाशोमया ऋतञ्जहत्यम् चाभीधात्तमसोऽध्यरायत ततो रात्रिरजायत ततः समुद्रोऽर्णवः समुद्रादर्णवादरिसंवत्सरो जायत अहोरात्राणि विदधद्विश्वस्य विशतो वशे सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत दिवम् च पृथिवीम् चान्तरिक्षमतो सुवः यत्पृथिव्यानुरस्वमान्तरिक्षे विरोधसे इमास्तरापो वर्णः पुनात्मघमर्षणः पुनन्तु वचनः पुनातु वर्णः पुनात्मघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरण्मयम् यावा पृथिव्योर्हिरण्मयकसदकृष्टिहकसुतः स नः सुभस्य कलशिरादिः आर्द्रञ्जलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जोमि स्वाहा अकार्यकार्यवकीर्णे स्वेनो गुरुमनः गुरुतल्पकः वर्णोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते ऋणो भूमिस्वमागो यस्वप्रवदन्ति धीराः आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजाभुवनस्य राजा वृषा पवित्रेण धिजानो अव्ये बृहत् सोमो वावृते सुपान इन्दुः जातवेदसे सुमराम सोमवरादीयतो विराहादिवेदः सरः परिषदति दुर्गाणि विश्वानावेव सिन्धुन्तु विराजगतिः तामग्निवर्णान् तपसात् पुरन्दीम् वैरोचनीम् कर्मफलेषु जुष्टान् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वान् गोष्ठपृथ्वीव पुराणपूर्वी भवादोकायतनयाजनयोः विश्वानिनो दुर्गः जातवेदः सिन्धन्ननावादुरितादिपर्षि अग्ने अक्रिवन्मनसा गृहाणो अस्माकम् गोध्यपितातनूनाम् उतनादितसहमानमुग्रमग्निगहुहेम परमात् सरस्तात् सरः परिषदति दुर्गाणि विश्वाक्षामत्येवोऽतिदुरितात् रत्नोषिखमेभ्योद्भरेषु सनाच्चोदानुभ्यश्रदस्यि स्वाञ्चागमे तनुवम् विप्रयस्वाश्मभ्यम् च सौभगमाययस्व गोभिर्दिष्टमेजो निषित्तन्दवेन्द्रविष्णोरनुसञ्जरेम नागस्य पृष्ठमपि सम्मृशा नो वैष्णवीम् लोकयमाजयन्ताम् भूरन्नमग्नये पृथिव्यै स्वाहा भुवोन्नम् वायवेन्दरिक्षाय स्वाहा सुवरन्नमादित्याय कृते स्वाहा भूर्भुवः सुवरन्नम् चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वाहा पितृभ्यो भूर्भुवः सुवरन्नमो भूरग्नये पृथिव्यै स्वाहा भुवो वायवेन्दरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवः स्वश्चन्द्रमसे दिग्भ्यः स्वाहा नमो देवेभ्यः स्वाहा पितृभ्यो भूर्भुवः सुवरग्न ओम् भूरग्नये
अग्नये च पृथिव्यै च महते स्वाहा भुवो वायवे चान्तरिक्षाय च महते स्वाहा सुवरादित्याय च दिवे च महते स्वाहा भूर्भुवः स्वश्चन्द्रमसे च नक्षत्रेभ्यश्च ऋग्भ्यश्च महते स्वाहा नमो देवेभ्यः भूर्भुवः सुवर्महरोम् पाहि नो अग्नये स्वाहा पाहि नो विश्ववेदसे स्वाहा यज्ञं वाहि विभावसो स्वाहा सर्वं वाहि जगत्कृतो स्वाहा पाहि नो अग्नयेकया पाह्योद्वितीयया पाह्योर्जं द्वितीयया पाहि गीर्भिश्च तस्रभिर्वसो स्वाहा यश्छन्दसा वृषभो विश्वरूपश्छन्दो भ्यश्छन्दास्य विशेष पुरोवाचो परिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः पितृभ्यो भूर्भुवः स्वच्छन्दो नमो ब्रह्मणे धारणं मे अस्मदिनाकरणं धारयिता भूया सङ्कर्णयो श्रुतं माज्यो ब्रह्ममामुष्यवो रुदन्दवः सत्यन्दवः श्रुतन्दवः शान्तन्दवो नमस्तभश्रमस्तभोदानन्दभो यज्ञन्दभो भूर्भुवः सुवर्ब्रह्मैतरुमासेतत्तवः यथा वृक्षस्य पुष्पिरस्य दूरात् गन्धो वात् एवं पुण्यस्य कर्मणो दूरात् गन्धो वात् यथा शिखारां कर्देव हितामवक्रामे यद्युगे युगे हवामि प्रेष्यामि कर्तं वदिष्यामीत्येवमुन्राधात्मानं जुगुप्सेत अणोरणीयान् महतो महीयानात्मा गुहायान् निहितोऽस्त्रिगन्धोः तमक्रतं पश्यतिवीदशोको धातुः प्रसादान् महिमानमीशन् सप्त प्राणाः प्रभवन्ति तस्मात् सप्ताज्यस्वमिरः सप्तरिवाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान्निहिताः सप्तसप्तान् अतः समुद्राकरयश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वामोषधयोरसाक्षयेनैष भूतस्तिष्ठञ्चन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां निर्विप्राणामेषो मृगाणां शेनो वृद्धाणागस्वरजर्मणानागुंसोमः पवित्रमच्छेदिरेभन्नो अजामेकान् लोहितशुक्रकृष्णां भव्यीं फलां जनयन्ति कुसुमरूपाम् अजो ह्येको जुषमाणानुषे तेजात्तेनाभुक्तभोगामजोऽन्यः अगंसश्चुभिरत्मसुरन्दरिक्षदत्तोदावे दिशदलितिर्तरोणसदा त्रिषद्वरसदुर्भव्योमसदत्या गोजारितजात्रियाऋतं बृहत् घृतम्यमिक्षणे घृतमस्य योनिर्घृते श्रुतो घृतमवस्य धाम अनुष्वदमावहमादयस्व स्वाहा कृतं वृषभवक्ष्यहव्यम् समुद्रादूर्मिरमधुमागुदारुवागुषुषासमृतत्वमारुड मृतस्य नाम वैय्यदस्ति युवा देवानाममृतस्य नाभिः वयन्नाम प्रप्रवामाघृतेनास्मिन् यज्ञे धारयामानमोभिः उपब्रह्माजुणवक्षस्य मानञ्जलशृङ्गोममे गौरहेतद सत्पादिशृङ्गात्रयोऽस्य पादात्वे शीर्षे सप्तस्तासोऽस्य त्रिधाबद्धो वृषभोरोरवीति महोदेवो वर्धागुणाविवेश त्रिधाहितं पणिभिर्गुह्यमानं कविदेवासो भृतमन्वविन्दन् इन्द्र एककुसूर्य एकञ्जजालवेनादे जग्गस्वधया निष्ठदक्षुः यो देवानां प्रथमं पुरस्ताद्विश्वादियो रुद्रो महर्षिः हिरण्यगर्भं पश्यतजायमानः सनो देवः शुभया सुकृत्या संयुनक्तो यस्मात् परन्ना परमस्ति विद्यत्यस्मान्नाणीयो लज्जायोऽस्ति कश्चित् वृक्षैव स्तब्धो दिविदिष्टस्ते कस्तेनेदं पूर्णं पुरुषेण सर्वं न कर्मणा न प्रलयाधनेन त्यागेनैके कृतत्वमानिषुः परेण नाकन्निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसर्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परिवृच्छन्ति सर्वे दर्भं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसक्तस्थं तत्राजहरं गगनं विरोगस्तस्मिन् ग्रन्थस्मृतिवासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्तेन तस्य प्रकृतिलीनस्य परस्तमहेश्वरः सहस्रशीर्षं विश्वाक्षं विश्वजम्भुवन्
विश्वन्नारायणं देवमक्षरं परमं परं विश्वतः परमान् नित्यं विश्वन्नारायणगहरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदं विश्वस्वात्मेश्वरकुशाश्वरं नारायणं महाध्येयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्चरत् सर्वं जाप्य नारायणस्य अनन्तमव्ययं कविकुसुसमुद्रेन्द्रं विश्वशम्भुवं पद्मकोशप्रदीकाशकहृदयं चाप्यधोमुखम् अधो निष्ठाविनस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमाकाकुलं भाति विश्वस्यायतनं महद सन्दरकशिशाविस्तुलं प्रत्याघोषरन्दिवं तस्यान्ते सुशरकसुसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठनं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽप्रभुग्विभयं तिष्ठन्नाहारमजलः कविः तिर्यपूर्ध्वपदश्चायी रश्मयस्तस्य सुन्दरा सन्तापयरिस्वं देहमापादतमस्तकः तस्य मध्ये मन्यशिखाणीयोऽर्थः व्यवस्थितः नीललोहितमध्यस्थात् विद्युल्लेखे वभास्वर हीवारशोकवत्तल्ली पीताभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सचिवः स हरिस्सेन्द्रस्तोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलन्द्रपति तत्र कारिणस्तदृशामण्डलकसुजर्गान् लोको स एष एतस्मिन् मण्डलेऽर्चिर्दीप्यते तानि सामानि सुसाम्नान् लोकोऽधय एष एतस्मिन् मण्डलेऽर्चिषि पुरुषस्तानि यजोगोषेदृशामण्डलकसुजर्गान् लोकस्यैषा त्रय्येव विद्यातपतिय एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो वनय्यश्चक्षुश्रोत्रमात्मा मनोमन्यर्मनुर्वृत्तिः सत्यो मित्रो वायुराकाशः प्राणो लोकपालः कः किङ्गन्धत् सत्यमन्नमृतो जीवो विश्वः कथमस्वयम्भुः ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिः ब्रह्मणः सायुज्यगुणोत्तेतासामेव देवानां सायुज्यगुणसाष्टागुं समानलोकतामाप्नोति य एवं वेदेत्युपनिषत् नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यश्च सर्वलिङ्गस्थापयति मन्त्रं पवित्रं सद्यो जातं प्रवक्ष्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदये उमापदये पशुपदये नमो नमः सत्यं परं ब्रह्म पुरुषं कृष्णलिङ्गम् ऊर्ध्वरेणं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्व
विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो येषु रुद्रस्तस्मै रुद्राय नमोऽस्तु तद्रुद्राय प्रजेतसे मेरुष्टमाय कल्पसे घोषे वृषन्तमनुहृदये सर्वो येषु रुद्रस्तस्मै रुद्राय नमोऽस्तु यस्य वेगं तत्यग्न्यहो कवनेव प्रत्येवाश्चाहुतयस्तिष्ठन्ति तोपदिश्चित्यै विश्ववाजैर्यञ्च अधिदेवागन्धर्वा मनुष्याः पितरोऽसुरास्तेषामो सर्वभूतानां माता मेदिनी माता मही सावित्री गायत्री जगत्युर्वी पृथ्वी बहुला विश्वा भूता कदमागाया सा सत्येत्यमृतेति वसिष्ठः आपोवामिदं सर्वं विश्वा भूतान्यावः प्राणावापः पशवः नमापो मृतमापः सम्राणापो विराडापः स्वराडापः छन्दागस्यापो ज्योतिगस्यापो यजुर्गस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापो आरभ्रन्तु पृथिवी भूतात्मात्मां वदन्तु ब्रह्मणस्पतिः ब्रह्मभूता पुनात्मां यदुच्छिष्टमवो जयद्वाजश्चरितं मम सर्वं पुरन्तु मामापो सदाञ्च प्रतिग्रहः स्वाहा अग्निष्टवामन्यष्टमन्यपदेष्टमन्यकृतेभ्यः पापेभ्यो रक्षन्तां यदन्ना पापमकारशं मनसा वाचा हस्ताभ्यां पद्भ्यामुदरेण शिष्टा हस्तबलो यत्किञ्चिदुरिदं मयि इदमहं माममुदयोनौ सत्ये ज्योतिषियो मे स्वाहा सूर्यष्टमामन्यष्टमन्यपदेष्टमन्यकृतेभ्यः पापेभ्यो रक्षन्तां यदरात्र्या पापमकारशं मनसा वाचा हस्ताभ्यां पद्भ्यामुदरेण शिष्टा रात्रिस्तदबलं वदो यत्किञ्चिदुरिदं मयि इदमहं माममुदयोनौ सूर्ये ज्योतिषो मे स्वाहा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षं गायत्रं छन्दं परमात्मनं स्वरूपं सायुज्यं विनियोगं ध्यायात्मवरदा देवी अक्षरं ब्रह्म संहितं गायत्री छन्दसा मातेरं ब्रह्म जुषस्महे यदन्नात् कुरुते पापं तदन्नात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापं तद्रात्र्यात् प्रतिमुच्यते सर्वभरणे महादेवी सन्ध्यामिते सरस्वती ओजोऽसि ओजोऽसि देवानां ब्राह्मणानासि विश्वमसि विश्वाय सर्वमसि सर्वाय विभोरों गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि सन्दर्शीमावाहयामि श्रियमावाहयामि गायत्री छन्दो विश्वामित्रश्रेष्ठविदा देवता ब्रह्माजलो विष्णुर्हृदयो रुद्रस्यामवीयो निप्राणापानो व्यानोदान समानाद प्राणाश्वेतवर्णा साङ्ख्याय सगोत्रा गायत्री चतुर्विगुणचक्षुरादिपदाशक्ष्ये पञ्चशीर्षोपनयने विनियोगः उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धने ब्राह्मणेभ्यो गतञ्जाता गच्छते विभासुरं स्तुतो मया वरदाने माता प्रचोदयन्ते पवने जाता आयुः पृथिव्यां द्रविणं ब्रह्मवर्क्षं मह्यन्तप्राप्यादं ब्रह्मलोकं ऋणिसूर्यादित्यो न प्रभावात्यक्षरं मधुक्षरं चिरदृशं सत्यं वेददृशमापो ज्योतिरसंकृतं ब्रह्मपूर्वस्वरम् ब्रह्ममेतुमां मधुमेतुमां ब्रह्ममेव मधुमेतुमां यास्ते सोमप्रजावत्सविशोऽहं दुष्वप्नहं दुरुष्टः यास्ते सोमप्राणादिष्टाञ्जहोमि ऋषुपर्णमयाजलं ब्राह्मणाय विद्यात् ब्रह्महत्यां वायते ये ब्राह्मणाः ऋषुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं वदन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देव सविदः प्रजावत्साभिः सौभगं परा दुष्वप्नेव सुवा विश्वादेव सविदः यद्भद्रं तन्महासुवा मधुवादारुदायते मधुक्षरन्ति सिन्धवः माध्वेन स्पन्दोषधीः मधुरक्तमधुषमधुमत्प्रार्थिमधुरः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुरागोसूर्यान् माध्येतावो भवन्तु नः
यदिवन्द्रिषु वर्णमयाजितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा ये गृह्णन्ति ये ब्राह्मणास्तु वर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मदेवानां पदवीः कवीनां विप्राणां महिषो मृगाणां शेनो रुद्राणागस्पतिर्वनानागुंसमः पवित्रमत्ये दिरेभन्नाम् अगुंसश्च निषद्भसुरन्द्ररिक्षरद्धोदावे दिशदधिकरदुरोषसुरो वृषर्वरससर्वसत्यो रससत्या रोजारुतजाधृजारुतं बहव ऋचेत्वा समिश्रवन्ति सरितो नधेनाः अन्तर्हृदा मनसा पूयमानाः ऋतस्य हारा अभिजालशीमि हिरण्ययो वेदसो मध्य आशाम् तस्मिन् सुवर्णामधुकुक्कुलायी भजन्नास्ते मधुदेवतानाभ्यः तस्यासे हरयः सप्ततीरे स्वरान्धानाम् ऋतस्य हाराम् यैरन्द्रिषु वर्णमयाजितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते गृह्णन्ति ये ब्राह्मणास्तु वर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ मेधादेवी युषमाणाः विश्वाजी भद्रासु मनस्याः प्रयाजुष्टा नुतमाना दुर्तान् बृहत्वरेम मिलिते सुवीराः प्रयाजुष्टनिर्भवमले विपदा ब्रह्मगतश्रीरतत्वयाः प्रयाजुष्टश्चित्रं विन्ददेव सुदानो जगत्भद्रगणो मेधे मेधां महेन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विता उभावा दत्तां पुष्करस्त्रया अप्सरासु दया मेधा गन्धर्वेषु जयन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषुधागस्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशगम्या ऊर्जस्वती वयसा पिन्वमाना सामां मेधा सुप्रतीकाभिषन्दान् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योऽभ्याजो ददातु अपैरप्रत्यमृतनागन्वैव स्वतो नाभयपुनादो अर्णं मनस्परेरिवाभिश्रीरागदैस्तदान्नश्रीपतिः परं मृत्यो न परे बन्धाय यस्मै त्वैतरो देवयानाद चक्षुष्मरेणुपदे ब्रवे विमानः प्रजागरे सोमोदवीरान् वादं प्राणं मनसान् वारकामहे प्रजापतिको मनश्च गोपाः सदा मृत्यो स्रायतां वात्मकसोच्चो जीवाजनामशीमहि अमुत्र भूयादयत्यमस्य बृहस्पते अभिजस्तेवमुञ्चः प्रत्योपदामश्विना मृत्परमस्मात् देवानामग्नेभिर्दाशिनीभिः हरिगहरन्दमनेन्द्रेवा विश्वस्येषानं वृषमं मुदीनाम् ब्रह्मस्वरूपमनुमेधमागादे नम्माविवधीर्विक्रमस्व शल्कैरग्निनिन्धान उभौ लोकौ समेमहम् उभयोर्लोकयोर्दधातमृत्युन्दराम्यहम् माशिरो मृत्यो मामधीर्मामेवलं विवृहो मा प्रमोषीः प्रजान् मामेरीर्षायुर्दक्षिणन्वा हविषाविधेम मानो महान्तमतमानो अर्भकं मानो क्षन्तमतमानो क्षतम् मानो भवेत्पितरमोदमातरं प्रजामानस्वनवोदतरीर्षः मानस्वोकेतुनये मानहायुषमानो गोषमानो श्रेषरीर्षः वीराजमानो प्रभावितो वधेर्हविष्मन्तो नमसा विधेमते प्रजापतेन पदेतान्यनिना विश्वाजातानि परिता बभूव यत्कामास्ते जुहमस्कन्नास्त्वयज्ञश्चामपदयोर्षीणाम् वृषेन्द्रः पुरेतनस्वस्थिता अभयङ्करः निर्मगैरामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकुनिवन्दना मृत्योर्मुक्षीयमामृताद ये ते सहस्रमेतं वाषा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवेदामहे मृत्यवे स्वाहा देवकृतस्तेन सो वैजनमसि स्वाहा मनुष्यकृतस्तेन सो वैजनमसि स्वाहा पितृकृतस्तेन सो वैजनमसि स्वाहा आत्मकृतस्तेन सो वैजनमसि स्वाहा अन्यकृतस्तेन सो वैजनमसि स्वाहा अस्मत्कृतस्तेन सो वैजनमसि स्वाहा यद्यवाचनक्तञ्जैनश्च कृतस्य वैजनमसि स्वाहा यत्स्वकण्ठश्च दाकृतस्तेनश्च
सही है सही सही ये पटकन फोटो फोटो है और ऑप्शन हो ओम श्री जय श्री अम्बयोर दुर्गावदाने यमदानाय भवन्ते चालसोमसागरो श्री वैनन्दश्यामा दधाते संतनगामिनं द्वन्द्वते सन्धीयते प्रजापतिरे एवं वेदा ओम यस्मिन् ब्रह्मात्रे सर्वमेतदा अनन्तलोकमिदं सर्वं तन्नारक्तप्रविलिन्यच्च यन्तदा प्रणेमान देवत्यं ब्रह्मे गोपाय यमृतयस्ते विराजो रामादिरोधे साई श्री रमता सदा पुरस्तारो अजर मुस्लिम आलय